भगवानात्रेयः दीर्घं जीवितमन्विच्छन् भरद्वाजमुपागमन् इन्द्रमुग्रतपा बुद्ध्वा शरण्यममरेश्वरम् ब्रह्मणा हि यथा प्रोक्तम् आयुर्वेदं प्रजापतिः जग्राह निखिलेनादामश्विनौ तु पुनस्ततः अश्विभ्यां भगवश्चक्र प्रतिपेदेह केवलम् ऋषिप्रोक्तो भरद्वाजस्तस्मात् शक्रमुपागमत् विघ्नभूताय दारोगाः प्रादुर्भूताः शरीरिणाम् तपोपवासाध्ययन ब्रह्मचर्यव्रतायुषाम् तदा भूतेष्वनुक्रोशं पुरस्कृत्य महर्षयः समेताः पुण्यकर्माणः पार्श्वे हिमवतः शुभे अंगिराजमगद्विश्च वसिष्ठः कश्यपो भृगुः आत्रेयो गौतमः सांख्यः पुलस्त्यो नारदोऽसितः अगस्त्यो वामदेवश्च मार्कण्डेयाश्वलायनौ पारीक्षिर्भिक्षुरात्रेयो भरद्वाजः कपिञ्जलः विश्वामित्राश्मरथ्यौ च भार्गवश्च वनोभिजे गार्ग्यः शाण्डिल्यकौण्डिल्यौ वाक्षिर्देवलगालवौ सांकृत्यो वैजवापिश्च कुशिको बादरायणः बडिशशरलोमा च कात्यायनाबुभौ काङ्कायन कैकशेयो धव्यो मरीच काश्यपौ शौनराक्षो हिरण्याक्षो योगाक्षः पैङ्गिरेव च शौनकः शाकुनेयश्च मैत्रेयो मैमतायनिः वैखानसा वालखिल्यास्तथा चान्ये महर्षयः ब्रह्मज्ञानस्य निधयो ब्रह्मस्य नियमस्य च तपसस्तेजसा दीप्ता पूयमाना इवाग्नयः सुखोपविष्टास्ते तत्र पुण्यां चक्रुः कथामिमाम् धर्मार्थकाममोक्षाणाम् आरोग्यं मूलमुत्तमम् रोगास्तस्यापहर्तारः श्रेयसो जीवितस्य च प्रादुर्भूतो मनुष्याणामन्तरायो महानयम् कस्यातेषां शमोपाय इत्युक्त्वा ध्यानमास्थिताः अथ ते शरणं शक्रं ददृशुर्ध्यानचक्षुषा स वक्ष्यति शमोपायं यथावदमरप्रभुः कः सहस्राक्षभवनं गच्छेत् पृष्ठं शचीपतिम् अहमर्थे नियुज्येयमत्रेति प्रथमं वचः
भरद्वाजो ब्रवीतस्मात् ऋषिभिस्य नियोजितः सशक्रभवनं गत्वा सुरर्षिगणमध्यगम् ददर्श बलहन्तारं दीप्यमानमिवानलम् सोऽभिगम्य जयाशीर्भिरभिनन्द्य सुरेश्वरम् प्रोवाच विनयाद्भीमान् ऋषीणां वाक्यमुत्तमम् व्याधयो हि समुत्पन्नाः सर्वप्राणिभयङ्कराः तद्ब्रूहि मे शमोपायं यथावदमरप्रभो तस्मै प्रोवाच भगवान् आयुर्वेदं शतक्रतुः पदैरल्पैर्मतिं बुद्ध्वा विपुलां परमर्शये हेतुलिङ्गौषधज्ञानं स्वस्थातुरपरायणम् त्रिसूत्रं शाश्वतं पुण्यं बुबुधेयं पितामहः सोऽनन्तकालं त्रिस्कन्धम् आयुर्वेदं महामतिः यथावदचिरात् सर्वं बुबुधे तन्मना मुनिः तेनायुरमितं लेभे भरद्वाजः सुखान्वितम् ऋषिभ्यो नधिकं तच्च शशंसानवशेषयन् ऋषयश्च भरद्वाजा जगृहुस्तं प्रजाहितम् दीर्घमायुश्चिकीर्षन्तो वेदं वर्धनमायुषः महर्षयस्ते ददृशुर्यथावज्ञानचक्षुषा सामान्यं च विशेषं च गुणान् द्रव्याणि कर्म च समवायं च तज्ज्ञात्वा तन्त्रोक्तं विधिमास्थिताः लेभिरे परमं शर्म जीवितं चाप्यनित्वरम् अथ मैत्री परः पुण्यम् आयुर्वेदं पुनर्वसुः शिष्येभ्यो दत्तवान् षड्भ्यः सर्वभूतानुकम्पया अग्निवेशश्च भेलश्च जतुकर्णः पराशरः हार्यकः क्षारपाणिश्च जगृहस्तन्मुने वचः बुद्धे विशेषस्तस्यासीनोपदेशान्तरं मुनेः तन्त्रस्य कर्ता प्रथमम् अग्निवेशो यथाभवत् अथ बेलादयश्चक्रुः स्वं स्वं तन्त्रं कृतानि च श्रावयामासुरात्रेयं सर्षिसङ्गं सुमेधसः श्रुत्वा सूत्रणमर्थानां ऋषयः पुण्यकर्मणाम् यथावत् सूत्रितमिति प्रहृष्टास्तयुः सर्व एवास्तु वंशास्तं सर्वभूतहितैषिणः साधुभूतेष्वनुक्रोश इत्युच्चैरब्रुवन् समम् तं पुण्यं शुश्रूषुः शब्दं दिवि देवर्षयः स्थिताः सामराः परमर्षीणां श्रुत्वा मुमुदिरे परम् अहो साध्विति निर्घोषो लोकान् स्त्रीनन्वनादय न
महसि स्निग्धगम्भीरो हर्षाद्भूतैरुदीरितः शिवो वायुर्भवौ सर्वभाभिरुन्मीलिता दिशः निपेतुः स जलाश्चैव दिव्या कुसुमवृष्टयः अथाग्निवेश प्रमुखान् विविशुर्ज्ञानदेवताः बुद्धिः सिद्धिः स्मृतिर्मेधा धृतिः कीर्तिः क्षमादया तानि चानुमतान्येषां तन्त्राणि परमर्षिभिः भवाय भूतसङ्घानां प्रतिष्ठां भुवि लेविरे शरीरेन्द्रियसत्त्वं सुखं दुःखं आयुस्तस्य हिताहितम् मानं च तच्च यत्रोक्तम् आयुर्वेदः स उच्यते शरीरेन्द्रियसत्त्वात्मसंयोगो धारिजीवितम् नित्यगश्चानुबन्धश्च पर्यायैरायुरुच्यते तस्यायुषः पुण्यतमो वेदो वेदविदां मतः वक्ष्यते यन्मनुष्याणां लोकयोरुभयोर्हितम् सर्वदा सर्वभावानां सामान्यं वृद्धिकारणम् ह्रासहेतुर्विशेषश्च प्रवृत्तिरुभयस्य तु सामान्यमेकत्वकरं विशेषस्तु पृथक्त्वकृत् तुल्यार्थता हि सामान्यं विशेषस्तु विपर्ययः सत्त्वमात्मा शरीरं च त्रयमेतत्त्रिदण्डवत् लोकस्तिष्ठति संयोगात् तत्र सर्वं प्रतिष्ठितम् स पुमाश्चेतनं तच्चाधिकरणं स्मृतम् वेदस्यास्य तदर्थं हि वेदोऽयं सम्प्रकाशितः खालीन्यात्मा मनः कालो दिशश्च द्रव्यसङ्ग्रहः सेन्द्रियं चेतनं द्रव्यं निरेन्द्रियमचेतनम् सार्थागुर्वादयो बुद्धिः प्रयत्नान्तः परादयः गुणाः प्रोक्ता प्रयत्नादि कर्म चेष्टितमुच्यते समवायो पृथग्भावो भूम्यादीनां गुणैर्मतः स नित्यो यत्र हि द्रव्यं न तत्रानियतो गुणः यत्राश्रिताः कर्मगुणाः कारणं समवायियत् तद्द्रव्यं समवायितु निश्चेष्टः कारणं गुणः संयोगे च विभागे च कारणं द्रव्यमाश्रितम् कर्तव्यस्य क्रिया कर्म कर्मणान्यदपेक्षते इत्युक्तं कारणं कार्यं धातुसाम्यमिवोच्यते धातुसाम्यक्रिया चोक्ता तन्त्रस्यास्य प्रयोजनम् कालबुद्धीन्द्रियार्थानां योगो मिथ्या न चाति च द्वयाश्रयाणां व्याधीनां त्रिविधो हेतुसङ्ग्रहः शरीरं सत्त्वसंज्ञं च व्याधीनामाश्रयो मतः
तथा सुखानां योगस्तु सुखानां कारणं समः निर्विकारः परस्वात्मा सत्त्वभूतगुणेन्द्रियैः चैतन्ये कारणं नित्यो द्रष्टा पश्यति हि क्रियाः वायुपित्तं कफश्चोक्त शारीरो दोषसङ्ग्रहः मानसः पुनरुद्दिष्टो रजश्च तम एव च प्रशाम्यत्यौषधैः पूर्वो दैवयुक्तिव्यपाश्रयैः मानसो ज्ञानविज्ञानधैर्यस्मृतिसमाधिभिः रूक्षः शीतो लघुः सूक्ष्मश्चलोथ विशदकरः विपरीतगुणैर्द्रव्यैः मारुतः सम्प्रशाम्यति सस्नेहमुष्णं तीक्ष्णं च द्रवमम्लं सरं कटु विपरीतगुणैः पित्तं द्रव्यैराशु प्रशाम्यति गुरुशीतमृदुस्निग्ध मधुरस्थिरपिच्छिलाः श्लेष्मणः प्रशमं याति विपरीतगुणैर्गुणाः विपरीतगुणैर्देशमात्राकालोपपादितैः भेषजैर्विनिवर्तन्ते विकाराः साध्यसम्मताः साधनं नत्वा साध्यानां व्याधीनामुपदिश्यते भूयश्चातो यथा द्रव्यं गुणकर्माणि वक्ष्यते रसनार्थो रसस्तस्य द्रव्यमापक्षितिस्तथा निवृत्तौ च विशेषे च प्रत्ययाखादयस्त्रयः स्वादुरं लोथलवण कटुकस्तिक्त एव च कषायश्चेति षट्कोऽयं रसानां सङ्ग्रहः स्मृतः स्वाद्वं ललवणा वायुं कषायस्वादुतिक्तकाः जयन्ति पित्तं श्लेष्माणं कषायकटुतिक्तकाः कट्वं ललवणा पित्तं स्वाद्वं ललवणा कफम् कटुतिक्तकषायाश्च कोपयन्ति समीरणम् किञ्चित् दोषप्रशमनं किञ्चित् धातुप्रदूषणम् स्वस्थवृत्तौ मतं किञ्चित् द्रविलं द्रव्यमुच्यते तत्पुनस्त्रिविधं प्रोक्तं जङ्गमौद्भिदपार्थिवम् मधुनिगोरसा पित्तं वसामज्जासृगामिषम् विन्मूत्रचर्मरेतोऽस्ति स्नायुशृङ्गनखाकुराः जङ्गमेभ्यः प्रयुज्यन्ते केशालोमानि रोचनाः सुवर्णं समलाः पञ्चलोहाः ससिकताः सुधा मनःशिलालेमणयो लवणं गैरिकाञ्जने भौममौषधमुद्दिष्टमौद्भिदं तु चतुर्विधम् वनस्पतिस्तथा विरुद्धानस्पत्यस्य भौषधैः फलैर्वनस्पतिः पुष्पैर्वानस्पत्यफलैरपि ओषध्यः फलपाकान्ता प्रतानैर्विरुधस्मृताः
मूलत्वक्सारनिर्यासनालस्वरसपल्लवाः क्षाराक्षीरं फलं पुष्पं भस्मतैलानि कण्टकाः पत्राणि शृङ्गाकन्दाश्च प्ररोहाश्च उद्भिदो गणः मूलिन्यः षोडशैकोना फलिन्यो 20 स्मृताः महास्नेहाश्च 4 पञ्चैव लवणानि च अष्टौ मूत्राणि सङ्ख्यातान्यष्टावेव पयांसि च शोधनार्थाश्च 6 वृक्षाः पुनर्वसु निदर्शिताः स एतान् वेत्ति संयोक्तं विकारेषु स वेदवेत् हस्तिदन्ती हैमवती श्यामा त्रिवृदतो गुडा सप्तला श्वेतनामा च प्रत्यक्षेणि गवाक्ष्यपि ज्योतिष्मती च बिम्बी च षण्पुष्पी विषाणिका अजगन्धा द्रवन्ती च क्षीरिणी चात्र षोडशी षण्पुष्पी च बिम्बी च चर्दने हैमवत्यपि श्वेता ज्योतिष्मती चैव योज्या शीर्षविरेचने एकादशावशिष्टायाः प्रयोज्यास्ता विरेचने इत्युक्ता नाम कर्माभ्यां मूलिन्यः फलिनी शृणु शङ्किन्यथ विडङ्गानि त्रकुशं मदनानि च धानागवमथेक्ष्वाकूजीमूतं कृतवेदनम् आनूपं सलजं चैव क्लीतकं विविधं स्मृतम् प्रकीर्या चोदकीर्या च प्रत्यक्पुष्पा तथा भया अन्तःकोटरपुष्पी च हस्तिपर्ण्याश्च शारदम् कम्पिल्लकारग्वधयो फलं यत्कुटजस्य च धामार्गवमथेक्ष्वाकूजीमूतं कृतवेदनम् मदनं कुटजं चैव त्रपुशं हस्तिपर्णिनी एतानि वमने चैव योज्यान्यास्थापनेषु च नस्तप्रच्छर्दने चैव प्रत्यक्पुष्पा विधीयते दशयान्यवशिष्टानि तान्युक्तानि विरेचने नामकर्मभिरुक्तानि फलान्येकोनविंशतिः सर्पिस्तैलं वसामञ्चा स्नेहोदिष्टश्चतुर्विधः पानाभ्यञ्जनबस्त्यर्थं नस्यार्थं चैव योगतः स्नेहनाजीवनावर्ण्या बलोपचयवर्धनाः स्नेहाहेते च विहिता वातपित्तकफापहाः सौवर्चलं सैन्धवं च विडमौद्भिदमेव च सामुद्रेण सहैतानि पञ्चसुर्लवणानि च स्निग्धान्युष्णानि तीक्ष्णानि दीपनीयतमानि च आलेपनार्थे युज्यन्ते स्नेहस्वेदविधौ तथा
अधोभागोर्ध्वभागेषु निरुहेष्वनुवासने अभ्यञ्जने भोजनार्थे शिरसश्च विरेचने शस्त्रकर्मणि वर्त्यर्थमञ्जनोत्सादनेषु च अजीर्णानाहयोर्वाते गुल्मे शूले तथोदरे उक्तानि लवणान्यूर्ध्वं मूत्राण्यष्टौ निबोध मे मुखानि यानि दिष्टानि सर्वाण्यत्रेयशासने अविमूत्रमजामूत्रं गोमूत्रं माहिषं च यत् हस्तिमूत्रमथोष्ट्रस्य हयस्य च खरस्य च उष्णं तीक्ष्णमथो रूक्षं कटुकं लवणान्वितं मूत्रमुत्सादने युक्तं युक्तमालेपनेषु च युक्तमास्थापने मूत्रं युक्तं चापि विरेचने स्वेदेष्वपि च तद्युक्तमानाहेष्वगदेषु च उदरेष्वथ चार्षस्सु गुल्मकुष्ठिरासिषु तद्युक्तमुपनाहेषु परिषेके तथैव च दीपनीयं विषघ्नं च कृनिघ्नं चोपदिश्यते पाण्डुरोगोपसृष्टानामुत्तमं शर्म चोच्यते श्लेष्माणं शमयेत्पीतं मारुतं चानुलोमये कर्षेत्पित्तमधोभागमित्यस्मिन् गुणसङ्ग्रहः सामान्येन मयोक्तस्तु पृथक्त्वेन प्रवक्ष्यते अविमूत्रं सतिक्तं स्यात् स्निग्धं पित्तावरोधि च आजं कषायमधुरं पथ्यं दोषान्निहन्ति च गव्यं समधुरं किञ्चित् दोषघ्नं कृमिकुष्ठनो कण्डूं च शमयेत्पीतं सम्यक् दोषोदरे हितम् अर्षशोकोदरघ्नं तु सक्षारं माहिषं सरम् हास्तिकं लवणं मूत्रं हितं तु कृमिकुष्ठिना प्रशस्तं बद्धविन्मूत्र विषश्लेष्मामयार्षसा सतिक्तं श्वासकासघ्नं मर्षोघ्नं चौष्ट्रमुच्यते वाजिनां तिक्तकटुकं पुष्टव्रणविशापहम् खरमूत्रमपस्मारो मायाग्रहविनाशनम् इति उक्तानि मूत्राणि यथा सामर्थ्ययोगतः अतः क्षीराणि वक्ष्यन्ते कर्म चैषां गुणाश्रये हविक्षीरमजाक्षीरं गोक्षीरं माहिषं च यत् उश्रीणामथनागीनां बडवाया स्त्रियास्तथा प्रायशो मधुरं स्निग्धं शीतं स्तन्यं पयोमतम् प्रीणनं ब्रह्मणं दृश्यं मेध्यं बल्यं मनस्करम् जीवनीयं श्रमहरं श्वासकासनिबर्हणम् हन्ति शोणितपित्तं च सन्धानं विहतस्य च सर्वप्राणभृतां साध्यं शमनं शोधनं तथा
तृष्णार्णं दीपनीयं च श्रेष्ठं क्षीणक्षतेषु च पाण्डुरोगेऽम्लपित्ते च शोषे गुल्मे तथोदरे अतिसारे ज्वरे दाहे श्वयथौ च विशेषतः योनिशुक्रप्रदोषेषु मूत्रेष्वप्रचुरेषु च पुरीषे ग्रथिते पथ्यं वातपित्तविकारिणा नस्याले पावगाहेषु वमनास्थापनेषु च विरेचने स्नेहने च पयः सर्वत्र युज्यते यथा क्रमं क्षीरगुणानेकैकस्य पृथक् पृथक् अन्नपानादिके ध्याये भूयो वक्ष्याम्यशेषतः अथापरे त्रयो वृक्षा पृथग्ये फलमूलिभिः स्नुर्यकास्तेषामिदं कर्म पृथक् पृथक् वमनेष्मन्तकं विद्यास्नुहि क्षीरं विरेचने क्षीरमर्कस्य विज्ञेयं वमने सविरेचने इमास्त्रीन् परान् वृक्षानाहुर्येषां हितास्त्वचः ऊतीयः कृष्णगन्धा च तिल्वकश्च तथा तरुः विरेचने प्रयोक्तव्यः पूतिकस्तिल्वकस्तथा कृष्णगन्धा परिसर्पे शोतेष्वर्षसु चोच्यते दद्रुविद्रधिगण्डेषु पुष्पेष्वप्यलजीषु च षड्वृक्षान् चोदनानेतान् विविद्याद्विचक्षणः नित्युक्ता फलमूल्यं स्नेहाश्च लवणानि च मूत्रं क्षीराणि वृक्षाश्च षड्येदिष्टपयस्त्वचः ओषधीनामरूपाभ्यां जानते ह्यजपावने अविपाश्चैव गोपाश्च ये चान्ये वनवासिनः न नामज्ञानमात्रेण रूपज्ञानेन वा पुनः ओषधीनां परां प्राप्तिं कश्चिद्वेदितमर्हसि योगविद्वाप्यरूपज्ञस्तासां तत्त्वविदुच्यते किं पुनर्यो विजानीयादोषधी सर्वथाभिषक् योगमासां तु यो विद्यात् देशकालोपपादितम् पुरुषं पुरुषं वीक्ष्य सज्ञेयोऽभिषगुत्तमः यथा विषं यथा शस्त्रं यथाग्निरशनिर्यथा तथौषधमविज्ञातं विज्ञातममृतं यथा औषधं ह्यनभिज्ञातं नामरूपगुणैस्त्रिभिः विज्ञातं चापि दुर्युक्तम् अनर्थायोपपद्यते योगादपि विषं तीक्ष्णमुत्तमं भेषजं भवेत् भेषजं चापि दुर्युक्तं तीक्ष्णं सम्पद्यते विषम् तस्मान्न भिषजायुक्तं युक्तिवाहेन भेषजम् धीमता किञ्चिदादेयं जीवितारोग्यकाङ्क्षिणा
कुर्यान्निपतितो मूर्ध्नि सशेषं वासवाशनिः सशेषमातुरं कुर्यान्नत्वज्ञमतमौषधम् दुःखिताय शयानाय श्रद्धधानाय रोगिणे योगेशजनिविज्ञाय प्राज्ञामानि प्रयच्छति त्यक्तधर्मस्य पापस्य मृत्युभूतस्य दुर्मतेः नरो नरकपाली स्यात् तस्य सम्भाषणादपि वरमाशीविषविषं क्वथितं ताम्रमेव वा पीतमत्यग्निसन्तप्ता भक्षिता वाप्ययो गुडाः न तुष्टतां वेषं बिभ्रता शरणागता गृहीतमन्नं पानं वा वित्तं वा रोगपीडिता विषग्बुभुर्षुर्मतिमानतस्वगुणसम्पदि परं प्रयत्नमातिष्ठेत् प्राणदस्याद्यथा नृणाम् तदेव युक्तं भैषज्यं यदारोग्याय कल्पते स चैव भिषजां श्रेष्ठो रोगेभ्यो यः प्रमोचये सम्यक् प्रयोगं सर्वेषां सिद्धिराख्याति कर्मणाम् सिद्धिराख्याति सर्वैश्च गुणैर्युक्तं भिषक्तमम् तत्र श्लोकाः आयुर्वेदागमो हेतुरागमस्य प्रवर्तनम् सूत्रणस्याभ्यनुज्ञानमायुर्वेदस्य निर्णयः सम्पूर्णं कारणं कार्यम् आयुर्वेदप्रयोजनम् हेतवश्चैव दोषाश्च भेषजं सङ्ग्रहेण च रसासप्रत्ययद्रव्यास्त्रिविधो द्रव्यसङ्ग्रहः मूलिन्यश्च फलिन्यश्च स्नेहाश्च लवणानि च मूत्रं क्षीराणि वृक्षाश्च षड्ये क्षीरत्वगाश्रयाः कर्माणि चैषां सर्वेषां योगायोगगुणागुणाः वैद्यापवादो यत्र स्था सर्वे च भिषजां गुणाः सर्वमेतत् समाख्यातं पूर्वाध्याये महर्षिणा इत्यग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते सूत्रस्थाने दीर्घञ्जीविति यो नाम प्रथमोऽध्यायः।